श्रीगणेशाय नमः। श्रीशिवाष्टोत्तरशतनामस्तोत्रम्। पार्वत्युवाच शरीरार्धमहं शम्भोर्येन प्राप्स्यामि केशव तदिदानीं समाचस्व स्तोत्रं शीघ्रफलप्रदम्। नारायण उवाच अस्ति गुह्यतमं गौरी नाम्नाम् अष्टोत्तरं शतम् शम्भोरहं प्रवक्ष्यामि पठतां शीघ्रकामदम्। ॐ अस्य श्री शिवाष्टोत्तरशतदिव्यनामस्तोत्रमाला मन्त्रस्य नारायण ऋषिः अनुष्टुप् छन्दः। श्री सदाशिव परमात्मा देवता गौरी उमा शक्तिः श्री साम सदाशिव प्रीत्यर्थे जपे विनियोगः। अथ ध्यानम्। शान्ताकारं शिखिरिशयनं नीलकण्ठं सुरेशं विश्वधारं स्फटिकसदृशं शुभ्रवर्णं शुभांगं गौरीकान्तं त्रितयनयनं योगिभिर्ध्यानगम्यं वन्दे शम्भुं भवभयहरं सर्वलोकैकनाथम्। धवलपुष्पमिन्दोर्मण्डले संनिविष्टं भुजगवलयहारं भस्मदिग्धाङ्गमीशं हरिणपरशुपाणिं चारुचन्द्रार्धमौलिं हृदयकमलमध्ये सन्ततं चिन्तयामि। श्रीविष्णुर्वाच ॐ शिवो महेश्वरः शम्भो पिनाकी शशिशेखरः वामदेवो विरूपाक्ष कपर्दी नीललोहितः सशङ्करः शूलपाणिश्खट्वाङ्गी विष्णुवल्लभः शिपिविष्टोऽम्बिकानाथ श्रीकण्ठो भक्तवत्सलः भवः सर्वस्त्रिलोकेशस्थितिकण्ठः शिवाप्रियः उग्रकपालिकामारी रन्धकासुरसूदनः गङ्गाधरललाटाक्ष कालकालः कृपानिधिः भीमः परशुहस्तश्च मृगपाणिर्जटाधरः कैलासवासी कवची कठोरस्त्रिपुरान्तकः वृषाङ्को वृषभारूढो भस्मोद्धूलितविग्रह सामप्रियस्वरमयस्त्रयीमूर्तिरनीश्वरः सर्वज्ञः परमात्मा च सोमसूर्याग्निलोचनः हविर्यज्ञमयः सोमः पञ्चवक्त्रः सदाशिवः विश्वेश्वरो वीरभद्रो गणनाथः प्रजापतिः हिरण्यरेता दुर्धर्ष गिरिशो नगः भुजङ्गभूषणो भर्गो गिरिधन्वा गिरिप्रियः कीर्तिवासा पुरारातिर्भगवान् प्रमथाधिपः मृत्युञ्जय सूक्ष्मतनुर्जगद्व्यापी जगद्गुरुः व्योमकेशो महासेना जनकश्चारुविक्रमः रुद्रो भूतपतिः स्थाणु रहिर्बुध्न्यो दिगम्बरः अष्टमूर्तिर्नेकात्मा सात्विकः शुद्धविग्रहः शाश्वतः खण्डपरशु रजः पाशविमोचकः मृडः पशुपतिर्देवो
महादेवोऽव्ययो हरिः पूषादन्तभिद्व्यग्रो दक्षाध्वरहरो हरः भगनेत्रभिद्व्यक्तो सहस्राक्षः सहस्रपात् अपवर्गो प्रदोनन्तस्तारकः परमेश्वरः ॐ शिवो महेश्वरः शम्भो पिनाकी शशिशेखरः वामदेवो विरूपाक्ष कपर्दी नीललोहितः सशङ्करः शूलपाणिश्खट्वाङ्गी विष्णुवल्लभः शिपिविष्टोऽम्बिकानाथ श्रीकण्ठो भक्तवत्सलः भवः सर्वस्त्रिलोकेशस्थितिकण्ठः शिवाप्रियः उग्रकपालिकामारी रन्धकासुरसूदनः गङ्गाधरललाटाक्ष कालकालः कृपानिधिः भीमः परशुहस्तश्च मृगपाणिर्जटाधरः कैलासवासी कवची कठोरस्त्रिपुरान्तकः वृषाङ्को वृषभारूढो भस्मोद्धूलितविग्रह सामप्रियस्वरमयस्त्रयीमूर्तिरनीश्वरः सर्वज्ञः परमात्मा च सोमसूर्याग्निलोचनः हविर्यज्ञमयः सोमः पञ्चवक्त्रः सदाशिवः विश्वेश्वरो वीरभद्रो गणनाथः प्रजापतिः हिरण्यरेता दुर्धर्ष गिरिशो नगः भुजङ्गभूषणो भर्गो गिरिधन्वा गिरिप्रियः कीर्तिवासा पुरारातिर्भगवान् प्रमथाधिपः मृत्युञ्जयः सूक्ष्मतनुर्जगद्व्यापी जगद्गुरुः व्योमकेशो महासेना जनकश्चारुविक्रमः रुद्रो भूतपतिः स्थाणु रहिर्बुध्न्यो दिगम्बरः अष्टमूर्तिर्नेकात्मा सात्विकः शुद्धविग्रहः शाश्वतः खण्डपरशु रजः पाशविमोचकः मृडः पशुपतिर्देवो महादेवोऽव्ययो हरिः पूषादन्तभिद्व्यग्रो दक्षाध्वरहरो हरः भगनेत्रभिद्व्यक्तो सहस्राक्षः सहस्रपात् अपवर्गो प्रदोनन्तस्तारकः परमेश्वरः ॐ शिवो महेश्वरः शम्भो पिनाकी शशिशेखरः वामदेवो विरूपाक्ष कपर्दी नीललोहितः सशङ्करः शूलपाणिश्खट्वाङ्गी विष्णुवल्लभः शिपिविष्टोऽम्बिकानाथ श्रीकण्ठो भक्तवत्सलः भवः सर्वस्त्रिलोकेशस्थितिकण्ठः शिवाप्रियः उग्रकपालिकामारी रन्धकासुरसूदनः गङ्गाधरललाटाक्ष कालकालः कृपानिधिः भीमः परशुहस्तश्च मृगपाणिर्जटाधरः कैलासवासी कवची कठोरस्त्रिपुरान्तकः वृषाङ्को वृषभारूढो भस्मोद्धूलितविग्रह सामप्रियस्वरमयस्त्रयीमूर्तिरनीश्वरः सर्वज्ञः परमात्मा च सोमसूर्याग्निलोचनः हविर्यज्ञमयः सोमः पञ्चवक्त्रः सदाशिवः
विश्वेश्वरो वीरभद्रो गणनाथः प्रजापतिः हिरण्यरेतादुर्धर्ष गिरिशो नगः भुजङ्गभूषणो भर्गो गिरिधन्वा गिरिप्रियः कीर्तिवासा पुरारातिर्भगवान् प्रमथाधिपः मृत्युञ्जय सूक्ष्मतनुर्जगद्व्यापी जगद्गुरुः व्योमकेशो महासेना जनकश्चारुविक्रमः रुद्रो भूतपतिः स्थाणु रहिर्बुध्न्यो दिगम्बरः अष्टमूर्तिर्नेकात्मा सात्विकः शुद्धविग्रहः शाश्वतः खण्डपरशु रजः पाशविमोचकः मृडः पशुपतिर्देवो महादेवो व्ययो हरिः पूषादन्तभिद्व्यग्रो दक्षाध्वरहरो हरः भगनेत्रविद्व्यक्तो सहस्राक्षः सहस्रपात् अपवर्गो प्रदोनन्तस्तारकः परमेश्वरः ॐ शिवो महेश्वरः शम्भो पिनाकी शशिशेखरः वामदेवो विरूपाक्ष कपर्दी नीललोहितः सशङ्करः शूलपाणिश्खट्वाङ्गी विष्णुवल्लभः शिपिविष्टोऽम्बिकानाथ श्रीकण्ठो भक्तवत्सलः भवः सर्वस्त्रिलोकेशस्थितिकण्ठः शिवाप्रियः उग्रकपालिकामारी रन्धकासुरसूदनः गङ्गाधरललाटाक्ष कालकालः कृपानिधिः भीमः परशुहस्तश्च मृगपाणिर्जटाधरः कैलासवासी कवची कठोरस्त्रिपुरान्तकः वृषाङ्को वृषभारूढो भस्मोद्धूलितविग्रहः सामप्रियस्वरमयस्त्रयीमूर्तिरनीश्वरः सर्वज्ञः परमात्मा च सोमसूर्याग्निलोचनः हविर्यज्ञमयः सोमः पञ्चवक्त्रः सदाशिवः विश्वेश्वरो वीरभद्रो गणनाथः प्रजापतिः हिरण्यरेतादुर्धर्ष गिरिशो नगः भुजङ्गभूषणो भर्गो गिरिधन्वा गिरिप्रियः कीर्तिवासा पुरारातिर्भगवान् प्रमथाधिपः मृत्युञ्जय सूक्ष्मतनुर्जगद्व्यापी जगद्गुरुः व्योमकेशो महासेना जनकश्चारुविक्रमः रुद्रो भूतपतिः स्थाणु रहिर्बुध्न्यो दिगम्बरः अष्टमूर्तिर्नेकात्मा सात्विकः शुद्धविग्रहः शाश्वतः खण्डपरशु रजः पाशविमोचकः मृडः पशुपतिर्देवो महादेवो व्ययो हरिः पूषादन्तभिद्व्यग्रो दक्षाध्वरहरो हरः भगनेत्रविद्व्यक्तो सहस्राक्षः सहस्रपात् अपवर्गो प्रदोनन्तस्तारकः परमेश्वरः ॐ शिवो महेश्वरः शम्भो पिनाकी शशिशेखरः वामदेवो विरूपाक्ष कपर्दी नीललोहितः सशङ्करः शूलपाणिश्खट्वाङ्गी विष्णुवल्लभः शिपिविष्टोऽम्बिकानाथ श्रीकण्ठो भक्तवत्सलः
भवः सर्वस्त्रिलोकेशस्थितिकण्ठः शिवा प्रियः उग्रकपालिकामारी रन्धकासुरसूदनः गङ्गाधरललाटाक्ष कालकालः कृपानिधिः भीमः परशुहस्तश्च मृगपाणिर्जटाधरः कैलासवासी कवची कठोरस्त्रिपुरान्तकः वृषाङ्को वृषभारूढो भस्मोद्धूलितविग्रह सामप्रियस्वरमयस्त्रयीमूर्तिरनीश्वरः सर्वज्ञः परमात्मा च सोमसूर्याग्निलोचनः हविर्यज्ञमयः सोमः पञ्चवक्त्रः सदाशिवः विश्वेश्वरो वीरभद्रो गणनाथः प्रजापतिः हिरण्यरेता दुर्धर्ष गिरिशो नगः भुजङ्गभूषणो भर्गो गिरिधन्वा गिरिप्रियः कीर्तिवासा पुरारातिर्भगवान् प्रमथाधिपः मृत्युञ्जय सूक्ष्मतनुर्जगद्व्यापी जगद्गुरुः व्योमकेशो महासेना जनकश्चारुविक्रमः रुद्रो भूतपतिः स्थाणु रहिर्बुध्न्यो दिगम्बरः अष्टमूर्तिर्नेकात्मा सात्विकः शुद्धविग्रह शाश्वतः खण्डपरशु रजः पाशविमोचकः मृडः पशुपतिर्देवो महादेवो व्ययो हरिः पूषादन्तभिद्व्यग्रो दक्षाध्वरहरो हरः भगनेत्रभिद्व्यक्तो सहस्राक्षः सहस्रपात् अपवर्गो प्रदोनन्तस्तारकः परमेश्वरः ॐ शिवो महेश्वरः शम्भो पिनाकी शशिशेखरः वामदेवो विरूपाक्ष कपर्दी नीललोहितः सशङ्करः शूलपाणिश्खट्वाङ्गी विष्णुवल्लभः शिपिविष्टोऽम्बिकानाथ श्रीकण्ठो भक्तवत्सलः भवः सर्वस्त्रिलोकेशस्थितिकण्ठः शिवा प्रियः उग्रकपालिकामारी रन्धकासुरसूदनः गङ्गाधरललाटाक्ष कालकालः कृपानिधिः भीमः परशुहस्तश्च मृगपाणिर्जटाधरः कैलासवासी कवची कठोरस्त्रिपुरान्तकः वृषाङ्को वृषभारूढो भस्मोद्धूलितविग्रह सामप्रियस्वरमयस्त्रयीमूर्तिरनीश्वरः सर्वज्ञः परमात्मा च सोमसूर्याग्निलोचनः हविर्यज्ञमयः सोमः पञ्चवक्त्रः सदाशिवः विश्वेश्वरो वीरभद्रो गणनाथः प्रजापतिः हिरण्यरेता दुर्धर्ष गिरिशो नगः भुजङ्गभूषणो भर्गो गिरिधन्वा गिरिप्रियः कीर्तिवासा पुरारातिर्भगवान् प्रमथाधिपः मृत्युञ्जय सूक्ष्मतनुर्जगद्व्यापी जगद्गुरुः व्योमकेशो महासेना जनकश्चारुविक्रमः रुद्रो भूतपतिः स्थाणु रहिर्बुध्न्यो दिगम्बरः अष्टमूर्तिर्नेकात्मा सात्विकः शुद्धविग्रह
शाश्वतः खण्डपरशु रजः पाशविमोचकः मृडः पशुपतिर्देवो महादेवो व्ययो हरिः पूषादन्तभिद्व्यग्रो दक्षाध्वरहरो हरः भगनेत्रभिद्व्यक्तो सहस्राक्षः सहस्रपात् अपवर्गो प्रदोनन्तस्तारकः परमेश्वरः ॐ शिवो महेश्वरः शम्भो पिनाकी शशिशेखरः वामदेवो विरूपाक्ष कपर्दी नीललोहितः सशङ्करः शूलपाणिश्खट्वाङ्गी विष्णुवल्लभः शिपिविष्टोऽम्बिकानाथ श्रीकण्ठो भक्तवत्सलः भवः सर्वस्त्रिलोकेशस्थितिकण्ठः शिवाप्रियः उग्रकपालिकामारी रन्धकासुरसूदनः गङ्गाधरललाटाक्ष कालकालः कृपानिधिः भीमः परशुहस्तश्च मृगपाणिर्जटाधरः कैलासवासी कवची कठोरस्त्रिपुरान्तकः वृषाङ्को वृषभारूढो भस्मोद्धूलितविग्रह सामप्रियस्वरमयस्त्रयीमूर्तिरनीश्वरः सर्वज्ञः परमात्मा च सोमसूर्याग्निलोचनः हविर्यज्ञमयः सोमः पञ्चवक्त्रः सदाशिवः विश्वेश्वरो वीरभद्रो गणनाथः प्रजापतिः हिरण्यरेता दुर्धर्ष गिरिशो गिरिशो नगः भुजङ्गभूषणो भर्गो गिरिधन्वा गिरिप्रियः कीर्तिवासा पुरारातिर्भगवान् प्रमथाधिपः मृत्युञ्जयः सूक्ष्मतनुर्जगद्व्यापी जगद्गुरुः व्योमकेशो महासेना जनकश्चारुविक्रमः रुद्रो भूतपतिः स्थाणु रहिर्बुध्न्यो दिगम्बरः अष्टमूर्तिर्नेकात्मा सात्विकः शुद्धविग्रहः शाश्वतः खण्डपरशु रजः पाशविमोचकः मृडः पशुपतिर्देवो महादेवो व्ययो हरिः पूषादन्तभिद्व्यग्रो दक्षाध्वरहरो हरः भगनेत्रभिद्व्यक्तो सहस्राक्षः सहस्रपात् अपवर्गो प्रदोनन्तस्तारकः परमेश्वरः ॐ शिवो महेश्वरः शम्भो पिनाकी शशिशेखरः वामदेवो विरूपाक्ष कपर्दी नीललोहितः सशङ्करः शूलपाणिश्खट्वाङ्गी विष्णुवल्लभः शिपिविष्टोऽम्बिकानाथ श्रीकण्ठो भक्तवत्सलः भवः सर्वस्त्रिलोकेशस्थितिकण्ठः शिवाप्रियः उग्रकपालिकामारी रन्धकासुरसूदनः गङ्गाधरललाटाक्ष कालकालः कृपानिधिः भीमः परशुहस्तश्च मृगपाणिर्जटाधरः कैलासवासी कवची कठोरस्त्रिपुरान्तकः वृषाङ्को वृषभारूढो भस्मोद्धूलितविग्रहः सामप्रियस्वरमयस्त्रयीमूर्तिरनीश्वरः सर्वज्ञः परमात्मा च
सोमसूर्याग्निलोचनः हविर्यज्ञमयः सोमः पञ्चवक्त्रः सदाशिवः विश्वेश्वरो वीरभद्रो गणनाथः प्रजापतिः हिरण्यरेता दुर्धर्ष गिरिशो नगः भुजङ्गभूषणो भर्गो गिरिधन्वा गिरिप्रियः कीर्तिवासा पुरारातिर्भगवान् प्रमथाधिपः मृत्युञ्जयः सूक्ष्मतनुर्जगद्व्यापी जगद्गुरुः व्योमकेशो महासेना जनकश्चारुविक्रमः रुद्रो भूतपतिः स्थाणु रहिर्बुध्न्यो दिगम्बरः अष्टमूर्तिर्नेकात्मा सात्विकः शुद्धविग्रहः शाश्वतः खण्डपरशु रजः पाशविमोचकः मृडः पशुपतिर्देवो महादेवोऽव्ययो हरिः पूषादन्तभिद्व्यग्रो दक्षाध्वरहरो हरः भगनेत्रभिद्व्यक्तो सहस्राक्षः सहस्रपात् अपवर्गो प्रदोनन्तस्तारकः परमेश्वरः ॐ शिवो महेश्वरः शम्भो पिनाकी शशिशेखरः वामदेवो विरूपाक्षः कपर्दी नीललोहितः सशङ्करः शूलपाणिश्खट्वाङ्गी विष्णुवल्लभः शिपिविष्टोऽम्बिकानाथ श्रीकण्ठो भक्तवत्सलः भवः सर्वस्त्रिलोकेशस्थितिकण्ठः शिवाप्रियः उग्रकपालिकामारी रन्धकासुरसूदनः गङ्गाधरललाटाक्ष कालकालः कृपानिधिः भीमः परशुहस्तश्च मृगपाणिर्जटाधरः कैलासवासी कवची कठोरस्त्रिपुरान्तकः वृषाङ्को वृषभारूढो भस्मोद्धूलितविग्रहः सामप्रियस्वरमयस्त्रयीमूर्तिरनीश्वरः सर्वज्ञः परमात्मा च सोमसूर्याग्निलोचनः हविर्यज्ञमयः सोमः पञ्चवक्त्रः सदाशिवः विश्वेश्वरो वीरभद्रो गणनाथः प्रजापतिः हिरण्यरेता दुर्धर्ष गिरिशो नगः भुजङ्गभूषणो भर्गो गिरिधन्वा गिरिप्रियः कीर्तिवासा पुरारातिर्भगवान् प्रमथाधिपः मृत्युञ्जयः सूक्ष्मतनुर्जगद्व्यापी जगद्गुरुः व्योमकेशो महासेना जनकश्चारुविक्रमः रुद्रो भूतपतिः स्थाणु रहिर्बुध्न्यो दिगम्बरः अष्टमूर्तिर्नेकात्मा सात्विकः शुद्धविग्रहः शाश्वतः खण्डपरशु रजः पाशविमोचकः मृडः पशुपतिर्देवो महादेवोऽव्ययो हरिः पूषादन्तभिद्व्यग्रो दक्षाध्वरहरो हरः भगनेत्रभिद्व्यक्तो सहस्राक्षः सहस्रपात् अपवर्गो प्रदोनन्तस्तारकः परमेश्वरः ॐ शिवो महेश्वरः शम्भो पिनाकी शशिशेखरः वामदेवो विरूपाक्षः कपर्दी नीललोहितः सशङ्करः शूलपाणिश्खट्वाङ्गी
खट्वाङ्गी विष्णुवल्लभः सिपिविष्टोऽम्बिकानाथ श्रीकण्ठो भक्तवत्सलः भवः सर्वस्त्रिलोकेशस्थितिकण्ठः शिवाप्रियः उग्रकपालिकामारी रन्धकासुरसूदनः गङ्गाधरललाटाक्ष कालकालः कृपानिधिः भीमः परशुहस्तश्च मृगपाणिर्जटाधरः कैलासवासी कवची कठोरस्त्रिपुरान्तकः वृषाङ्को वृषभारूढो भस्मोद्धूलितविग्रह सामप्रियस्वरमयस्त्रयीमूर्तिरनीश्वरः सर्वज्ञः परमात्मा च सोमसूर्याग्निलोचनः हविर्यज्ञमयः सोमः पञ्चवक्त्रः सदाशिवः विश्वेश्वरो वीरभद्रो गणनाथः प्रजापतिः हिरण्यरेता दुर्धर्ष गिरिशो नगः भुजङ्गभूषणो भर्गो गिरिधन्वा गिरिप्रियः कीर्तिवासा पुरारातिर्भगवान् प्रमथाधिपः मृत्युञ्जय सूक्ष्मतनुर्जगद्व्यापी जगद्गुरुः व्योमकेशो महासेना जनकश्चारुविक्रमः रुद्रो भूतपतिः स्थाणु रहिर्बुध्न्यो दिगम्बरः अष्टमूर्तिर्नेकात्मा सात्विकः शुद्धविग्रह शाश्वतः खण्डपरशु रजः पाश विमोचकः मृडः पशुपतिर्देवो महादेवो व्ययो हरिः पूषादन्तभिद्व्यग्रो दक्षाध्वरहरो हरः भगनेत्रभिद्व्यक्तो सहस्राक्षः सहस्रपात् अपवर्गो प्रदोनन्तस्तारकः परमेश्वरः श्रीशिवरहस्यान्तर्गते विष्णुप्रोक्तं शिवाष्टोत्तरशतनामस्तोत्रम् श्रीशिवार्पणमस्तु। ॐ श्री शिवाय नमः।